पितरं प्रणयेन विचुम्बति सा परितः परिधावति खेलति सा हरिणीव समुच्छलतीह सदा हृदि सौख्यसुधालहरीव सुता विकटास्फुटवर्णपदं वदति यतते वदितुं विविधैः विधिभिः नयनेऽपि पितुश्च निमीलयति तनया जननीं परितोषयति परिहासपरा मृदुला रुचिरा जनकस्य तनुं परिरोहति सा शिशुकेलिकलां तनुते तनया हृदयं सुखितं कुरुते क्रियया रुचिरा मधुरा चपला सरला वहतीव नदी तरला तरला भुवि सर्वसुतासु च सा विरला हृदि राजति भाति सदा मृदुला गगने निशि भाति शशि न तथा तनयाननमत्र विभाति सदा लसतीह न कापि शुभास्तु क्षमा हसतीह सुता यदि मत्पुरतः मधुपस्य रसो न तथा मधुरः गदतीह सुता वचनं मधुरं किमु पाटलपुष्पसुगन्धभरं तनयाननतो भरतीव जलम् लघुकैः दशनैः दशतीह सुता करयोः निगडेन च नय्यति सा पितुरङ्कगतालपतिः सुता वदकस्य मनोहरते नहि सा न शमेन कदापि च तिष्ठति सा सहसैव वृथा ननु क्रन्दति सा मन इच्छितवस्तु कृते रुषिता सहतेन विलम्बमहोतनया गृहनिर्मितवस्तु न खादति सा विपणिं नयमां गदतीह सदा यदि नाटयतेऽभिमुखं त्वशनं विमुखे सति थूत्कुरुते त्वरितम् जननी यदि नास्ति गृहे सुलभा जनकस्य वशेन भवेत्तनया यततेऽत्र निभालयितुं जनकः बहुचञ्चलतां कुरुते चपला विगता जनकेन समं स्वपितुं शृणुते शिशुगीतमियं मधुरं परिपृच्छति भूरि कथाः पितरम् उदरेऽत्र पितुः धरति स्वकरम्
जननी तनयां खलु स्नापयते मलिनं वसनं परिवर्तयते जनकोऽपि सुतां शिरसा वहति सुतया सह खेलति जल्पति च प्रविलोक्य सुतां बहुखेलरतां जनकोऽत्र मुदैव च भाययति निजकष्टमहो मनसा पिबति वदने स्वशिशोः मुदमातनुते तनया हठतो जनको विवशः हयरूपगतः चलतीह तथा तनया परिरोहति पीठतलम् अनया कलया मिलतीह सुखम् प्रभजामि सुखेन सुतां बहुशः सुतया सह याति पितुः समयः शिशुकेलिकथा घटते भवने कवितां रचयामि सुता विषये भुवनेऽस्ति चकामधुरान् मधुरा सुभगात् सुभगा ललिता ललिता निगदामि तदा भवतां पुरतः मधुनोऽपि सुता प्रकृतिः मधुरा मधुनोऽपि सुता प्रकृतिः मधुरा मधुनोऽपि सुता प्रकृतिः मधुरा।